तेलंगानाराज्ये निर्वाचनप्रचारः अस्ति चरमस्तरे। भाजपादलस्य वरिष्ठः नेता अमितशाहः अद्य निजामाबाद इत्यत्र रंगारेड्डी इत्यत्र च कुर्यात् निर्वाचनप्रचारयात्राः। तत्रैव कांग्रेस नेता राहुल गान्धी अथ च DK शिवकुमारः अपि हैदराबाद इत्यत्र करिष्यति नैर्वाचनिकप्रचारम्। राजस्थानराज्ये विधानसभानिर्वाचने भविष्यमाणाय मतदानाय निर्वाचनायोगेन कृता सुदृढा व्यवस्था। डिसेम्बर मासिके तृतीये दिवसे भविष्यति परिणामानाम् उद्घोषणम्। उत्तरकाश्याः सिल्क्यारा सुरंगायां निबद्धानाम् 41 श्रमवीराणां संरक्षणाय सर्वसम्भवप्रयासाः प्रवर्तमानाः। अधुना यावत् 46 मीटर् मितम् अभवत् ड्रिलिंग इति, परं प्राविधिककारणेन ड्रिलिंग प्रक्रियायाम् आगता बाधा। इस्राएल हमास समूहयोः मिथः अद्य प्रभृति चतुर्दिवसीयः संघर्षविरामः। बन्धकमहिलानां बालानां च प्रथमसमूहं मुक्तं करिष्यति हमास समूहः। गाजा क्षेत्रे अतिरिक्ता मानवीय सहायता भवेत् उपलब्धा। दलनायकस्य सूर्यकुमार यादवस्य अथ च ईशान किशन इत्यस्य अर्धशतकनिर्मितिपुरस्सरं T20 क्रीडाशृङ्खलायाः प्रथमस्पर्धायां भारतेन ऑस्ट्रेलियादलं स्तोभद्वयेन पराजितम्। शृङ्खलायां भारतम् अग्रत्वं भजते। दलयोः मिथः रविवासरे भवेत् द्वितीया स्पर्धा। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। दक्षिणभारतीये तेलंगानाराज्ये नवम्बर मासान्ते विधानसभानिर्वाचनम् अनुष्ठास्यते। तदर्थं निर्वाचनप्रचारः तत्र सजवं विधीयमानः अस्ति। राजस्थाने निर्वाचनप्रचारस्य समाप्तेः अनन्तरं सकलानि अपि दलानि तत्र तेलंगानाराज्ये मतदातॄन् आकृष्टुं प्रयतमानानि सन्ति। केन्द्रीयगृहमन्त्रिणः वरिष्ठभाजपादलस्य नेतुः अमितशाहस्य अद्य तेलंगानाराज्यस्य अनेकेषु विधानसभाक्षेत्रेषु जनसभाः आयोज्यमानाः सन्ति। तत्र सर्वादौ अमितशाहः निजामाबादस्य आर्मूर् विधानसभासने विशालजनसभां सम्बोधयेत्। तावत् मध्याह्नानन्तरम् अमितशाहः रंगारेड्डी जनपदस्य राजेन्द्रनगर विधानसभाक्षेत्रे भव्यप्रचारयात्रां समाचरेत्। ततश्च सायङ्काले गृहमन्त्री रंगारेड्डी जनपदस्य सेरिलिंगमपल्ली स्थले अपि प्रचारं समाचर्य भाजपादलस्य शक्तिं प्रदर्शयिष्यति। अनन्तरं च प्रायः सायं 5 वादने हैदराबादस्य अंबरपेट स्थाने प्रचारपुरस्सरं भाजपा नेता दलसमर्थने मतदानाय निवेदयिष्यति इति। कांग्रेस दलेन अपि तेलंगानाराज्ये सतीव्रं प्रचाराः समाचर्यन्ते। कांग्रेस दलस्य अध्यक्षः मल्लिकार्जुन खड़गेः नलगोंडा आलमपुरयोः जनसभाः सम्बोधयिष्यति। तत्रैव राहुल गान्धिः जुक्कल, मेडक, तंदूर, खैरताबाद इति स्थानेषु प्रचारयात्राः समाचरिष्यति। तत्रैव कांग्रेस दलस्य महासचिवा प्रियंका गान्धिः अपि अद्य तेलंगानाराज्यस्य पालकुर्थी, हुस्नाबाद, धरमपुरी स्थलेषु नैर्वाचनिकसभाः सम्बोधयेत्। राजस्थानराज्ये विधानसभानिर्वाचनाय श्वः मतदानम् आयोजयिष्यते। निर्वाचनायोगेन तत्र मतदानार्थं सकलाः सज्जताः सम्पूरिताः। प्रदेशस्य 99,100 आसनेषु श्वः प्रातः 7 वादनतः मतदानं समारप्स्यते। तावत् राज्ये गुरुवासरे सायं 6 वादने प्रचाराभियानम् अवसितम् आसीत्। साम्प्रतं प्रत्याशिनः प्रतिद्वारम् उपेत्य जनसमर्थनं याचन्ते। अपरतः निर्वाचनायोगः आरक्षिदलं च राज्ये शान्तिपूर्णं भयमुक्तं च मतदानं सुनिश्चेतुं सकलाः आवश्यकताः सज्जाः सम्पूरिताः च। निर्वाचनप्रचारावधौ राहुल गान्धी द्वारा प्रधानमन्त्रिणं नरेन्द्र मोदिनमालक्ष्य कृतायाम् असमीचीनायां टिप्पण्यां भाजपादलप्रवक्ता गोपालकृष्णः अग्रवालः तदीयां कठोरालोचनां कृतवान्। सः उक्तवान् यत् कांग्रेस दलस्य वैचारिकस्थितिः नास्ति समीचीना, यतः तद्दलीयाः सर्वत्र प्रधानमन्त्रिणम् आलक्ष्य असमीचीनां टिप्पणीं कुर्वन्तः दृश्यन्ते। कांग्रेस राजस्थान में बुरी तरह से परास्त होने के कगार पे है। यहाँ की जनता ने उनको पूरी तरह से नकार दिया है और भारतीय जनता पार्टी के साथ यहाँ की जनता खड़ी हो गई है। आदरणीय मोदी जी ने जिस तरह से जनता के साथ संवाद किया
जिस तरह से उनका स्नेह समर्थन भारतीय जनता पार्टी के पक्ष में खड़ा किया है, वो अपने आप में यह दर्शाता है कि राजस्थान की जनता भारतीय जनता पार्टी के साथ उसकी विजय के लिए पूरी तरह से समर्थन में खड़ी हुई है। और यह अपने आप में बड़ा दुर्भाग्यपूर्ण है कि ये जो देश की सबसे बड़ी अपोजिशन पार्टी जो अपने आप को कहती है, उसकी वैचारिक स्थिति इतनी खराब है कि उनके पास केवल मोदी जी को गलत शब्द उनके खिलाफ इस्तेमाल करने के अलावा कोई रास्ता नहीं है। उत्तरकाशीस्थलस्य सिल्क्यारा सुरंगायां निरुद्धानाम् 41 श्रमवीराणां निष्कासनाय सर्वसम्भवप्रयासाः क्रियमाणाः सन्ति। सहायताकर्मिणः सिल्क्यारा सुरंगायां 46.8 मीटर् मितं यावत् सुरंगायाः अन्तर्वर्ति भागं प्राप्तवन्तः। ऑगर ड्रिलिंग मशीन इत्येतस्मिन् विशेषे यन्त्रे समस्या कारणेन कार्यं तत्र अवरुद्धं जातं। तावत् राज्यकेन्द्रप्रशासनम् अनारतं सहायताभियाने दृष्टिं सन्धारयतः। श्रमिकाणां बहिः निष्क्रमणेन समं तेषां भोजनं मानसिक-शारीरिकस्वास्थ्यं च निध्याय विशेषप्रबन्धाः प्रकल्पिताः सन्ति। मद्यमुक्तभारताभियानं संवर्धयन् केन्द्रप्रशासनस्य सामाजिकन्यायाधिकारिता विभागः महत्वपूर्णं पदक्षेपम् आचरितवान्। मन्त्रालयः बृहस्पतिवासरे इस्कॉन इति संस्थायाः सहयोगेन युवभिः, महिलाभिः, छात्रैः अथ च समुदायेन सह मद्यमुक्तभारताभियानसन्देशं प्रसारयितुं सहमतिपत्रं हस्ताक्षरितवान्। एतस्मिन् अवसरे इस्कॉन संस्थायाः युवपरिषदः अध्यक्षः सुन्दरगोपालदासः अपि उपस्थितः आसीत्। केन्द्रीय सामाजिक न्यायाधिकारिता मंत्री डॉक्टर वीरेन्द्र कुमारः तत्र उक्तवान् यत् 47-अधिक-2000 यावत् विकसितभारतस्य लक्ष्यावाप्तये संघटितप्रयासः अपेक्षितः अस्ति। अथ च मद्यमुक्तभारताभियाने इस्कॉन संस्थायाः प्रयासः अपि युक्तः भविष्यति इति। 2047 में भारत को हम विकसित राष्ट्र बनाने का जो विजन लेकर चल रहे हैं, उसमें सबका साथ, सबका विकास, सबका विश्वास और इसमें सभी का सामूहिक प्रयास। तो नशा मुक्त भारत अभियान में सभी के सामूहिक प्रयासों में इस्कॉन का भी प्रयास आज से जुड़ जाएगा। इस्राएल हमास संघर्ष मध्ये अद्य चतुर्दिनात्मकः संघर्षविरामः समारप्स्यते। स्थानीय समयानुसारं प्रायः 7 संघर्षविरामः आरप्स्यते। अत्रान्तरे कतरदेशे मध्यस्थैः उक्तं यत् अद्य 13 इस्राएल वास्तव्याः बालाः च विमोचयिष्यन्ते। पक्षद्वयेन कथितं यत् एषः संघर्षविरामः अस्थायित्वेन अस्ति। तत्रैव संघर्षविरामस्य अन्तर्गतं गाज़ास्थले अतिरिक्तं मानवीयसाहाय्यम् अद्य प्रभृति प्रेषयिष्यते। चतुर्दिनात्मके संघर्षविरामे 50 बन्धकाः विमोचयिष्यन्ते। अत्रान्तरे इस्राएल देशस्य कारागृहे बन्दीकृताः फिलिस्तीनवासिनाम् अपि विमोचनस्य सम्भावना अस्ति। चीन देशे बालेषु श्वाससम्बद्धस्य रोगस्य निमोनिया इति ज्वरस्य च घटनानां समेधनानन्तरं विश्वस्वास्थ्यसङ्घटनेन 24 होरावधौ सविस्तरं सूचना अभियाचिता। चीनदेशे समेधमानस्य रोगस्य एतां स्थितिं निध्याय प्रमुखाः वैज्ञानिकाः महामारीपराम् आशङ्कां सञ्चेतितवन्तः। तत्र चीनदेशे प्रोग्राम फॉर मॉनिटरिंग इमर्जिंग डिजीज इत्येतस्याः सञ्चेतनायाः अनन्तरं तत्र अन्ताराष्ट्रिया चिन्ता समुत्पन्ना, यतो हि एषा सञ्चेतना कोविड-19 महामार्याः सञ्चेतना समाना एव। उक्तरोगस्य चिकित्सावश्यकतां सबलं प्रतिपादयन् हॉलैण्ड् देशस्य विषाणुविशेषज्ञः मैरियन कूपमेन्स् इत्येषः सतर्कतावधानार्थं कथितवान् अस्ति। तावत् सार्वजनिकस्वास्थ्यविशेषज्ञः उक्तवान् यत् चीनदेशे समेधमानस्य रोगस्य वर्तमानां स्थितिं दृष्ट्वा विश्वस्वास्थ्यसङ्घटनम् अन्ताराष्ट्रियस्वास्थ्यनियमानुसारं पदक्रमान् उत्थापयेत् इति। आयर्लैण्ड् देशस्य राजधान्यां डब्लिन् नगरे पार्नेल् स्क्वायर इत्यत्र लवित्रक्रीडा घटनायां 3 बालाः समेत्य 5 जनाः व्रणिताः जाताः। व्रणिताः उपचारार्थं चिकित्सालये प्रेषिताः सन्ति। प्रधानमन्त्री लियो वराडकर इत्येषः दुर्घटनाम् आलक्ष्य दुःखं प्रकटितवान्।
आयर्लैंड देशस्य राजधान्यां डब्लिन् नगरे लवित्रघटनायाः अनन्तरं प्रदर्शनकारिणः बस्यानम् आरक्षियानं च ज्वालितवन्तः। सममेव प्रदर्शनकारिणः विश्रामालये हिंसाचरणम् अपि आचरितवन्तः। पञ्चस्पर्धात्मिकायाः T20 क्रीडाशृङ्खलायाः प्रथमस्पर्धा भारत-ऑस्ट्रेलिया-दलयोः मिथः विशाखापट्टनम् इत्यत्र अभवत्। तत्र दलनायकस्य सूर्यकुमारयादवस्य अथ च ईशान किशन इत्यस्य अर्धशतकधावनाङ्कनिर्मितिपुरस्सरं भारतेन ऑस्ट्रेलियादलं स्तोभद्वयेन पराजितं कृतम्। प्रतियोगिताशृङ्खलायां भारतम् अधुना 1-0 इत्यन्तरालेन अग्रत्वं भजते। अवधातव्यं यत् दलयोः मिथः द्वितीया स्पर्धा रविवासरे खेलिष्यते इति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।